Namaste, my name is Rekha. My course is Diploma in Sanskrit Bhasha. My paper is Sanskrit Speaking and Writing Skills. And myself is Rekha. Namo Namaha Sarvebhyaha. Aham Rekha. Aham Parvat Reddy Kulabhushana Ashokasya Bharya Rekha. Aham Bharatadeshe Karnataka Rajye बेंगलूरु नगरे वसामि। मम गृहे मम पति मम पुत्रः श्वशुरः च सन्ति। मम ज्येष्ठपुत्रः धारवाडनगरे राष्ट्रोत्थानविद्याकेन्द्रे अष्टमकक्षे पठति। मम कनिष्ठपुत्रः पञ्चमकक्षे पठति। मम भर्ता TCS कार्यालये तन्त्रशाखाभियन्ता इति कार्यं करोति। अहं गृहिणी अस्मि। अहम् अबाकस् विषये शिक्षिका अस्मि। प्रति शनिवासरे रविवासरे च छात्राः पाठं पठामि। अहं प्रतिदिनं भगवद्गीता श्लोकानि अभ्यासं करोमि। धन्यवादः। नमस्ते।